शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम्। प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गणेश्वरो गणक्रीडो गणनाथो गणाधिपः। एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः। लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः। सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः। भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः। हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः। नन्दनो लम्पटो भीरुर्मेघनादो गणञ्जयः। विनायको विरूपाक्षो धीरशूरो वरप्रदः। महागणपतिर्बुद्धिप्रियक्षिप्रप्रसादनः। रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः। कुमारगुरुरीशानपुत्रो मूषकवाहनः। सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः। अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः। कटङ्कटो राजपुत्रः शालकः सम्मितोमितः। कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः। भूपते भुवनपते भूतानां पतिरव्ययः। विश्वकर्ता विश्वमुखो विश्वरूपो निधिकृणिः। कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः। ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः। हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः। कराहतिध्वस्तिसिन्धुसलिलः पूषदन्तभित्। उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालनः। किरीटी कुण्डलीहारी वनमाली मनोमयः। वैमुख्यहतदैत्यश्रीः पादाहतिजितक्षितिः। सत्यो जातस्वर्णमुञ्जमेखली दुर्निमित्तः हृत्। दुःस्वप्नः हृत्प्रसहनो गुणीनादप्रतिष्ठितः। सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः। पीताम्बरः खण्डरदः खण्डेन्दुकृतशेखरः। चित्राङ्कश्यामदशनो फालचन्द्रश्चतुर्भुजः। योगाधिपस्तारकस्थः पुरुषो गजकर्णकः। गणाधिराजो विजयस्थिरो गजपतिध्वजी। देवदेवस्मरप्राणदीपको वायुकीलकः। विपश्चिद्वरदो नादो नादभिन्नबलाहकः। वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः। इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः। शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः। शम्भुतेजाः शिवाशोकहारी गौरी सुखावहः। उमाङ्गमलजो गौरी तेजो भूस्वध्वनीभवः। यज्ञकायो महानादो गिरिभस्माशुभाननः। सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुप्श्रुतिः। ब्रह्माण्डकुम्भश्चिद्व्योमफालः सत्यशिरोरुरः। जगज्जन्मलयोन्मेषनिमेषोऽज्ञर्कसोमदृक्। गिरीन्द्रैकरदो धर्माधर्मोष्ठः सामबृंहितः। ग्रहक्षदसनो वाणी जिह्वो वासवनासिकः। कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलीकस्तारकानकः। भ्रूमध्यः संस्थितकरो ब्रह्मविद्यामदोत्कटः। व्योमनाभिः श्रीहृदयो मेरुपृष्ठो नवोदरः। कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः। पृथ्वीकटिसृष्टिलिङ्गः शैलोरुट्टस्रजानुकः। पाताळजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः। ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशालिवियत्केलिसरोवरः। सद्भक्तध्याननिगडः पूजावारीनिवारितः। प्रतापी कश्यपसुतो गणपोविष्टपी बली। यशस्वी धार्मिकस्वोजा प्रथमः प्रथमेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्राशिरोधृतपदो ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीर्भोगदाभूषितासनः। सकामदायिनी पीठस्फुरदुग्रासनाश्रयः। तेजोवती शिरोरत्नं सत्यानित्यावतंसितः। सविज्ञनाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः। लिपिपद्मासनाधारो वह्निधामत्रयाश्रयः। उन्नतप्रपदो गूढगुल्फः संवृत्तपाष्णिकः। पीनजङ्घश्लिष्टजानुस्थूलोरुप्रोन्नमत्कटिः। निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदस्तुङ्गसव्यदन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः। सर्पकक्ष्योदराबन्धः सर्पराजोत्तरेयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः। श्वेतश्वेताम्बरधर श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरश्वेतचामरवीजितः। सर्वावयवसम्पूर्णसर्वलक्षणलक्षितः। सर्वाभरणशोभाढ्य सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम्। सर्वदैककरः शाङ्गी बीजापूरी गदाधरः। इक्षुचापधरः शूली चक्रपाणिः सरोजभृत्। पालीधृतोत्पलशाली मञ्जरीभृत्स्वदन्तभृत्। कल्पवल्लीधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान्मुक्तरायुधः। पूर्णपात्रीकम्बुधरो विधृतालिसमुद्गकः। मातुलुङ्गधरश्च्यूतकलिकाभृत्कुठारवान्। पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथो विनायकरतिप्रियः। महालक्ष्मीप्रियतमः सिद्धलक्ष्मी मनोरमः। रमारमेशपूर्वाङ्गो दक्षिणो मामहेश्वरः। महीवराहवामाङ्गो रतिकन्दर्पपश्चिमः। आमोदमोदजननः सप्रमोदप्रमोदनः। समेधितसमृद्धश्रीवृद्धिसिद्धिप्रवर्तकः। दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रीकृत्तदौर्मुख्यदुर्मुखः। विघ्नसम्पल्लवोपज्ञसेवो निद्रमदद्रवः। विघ्नकृन्निघ्नचरणो द्राविडी शक्तिसत्कृतः। तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः। वसुन्धरामदोन्नद्धमहाशङ्खनिधिप्रभुः। नमत्वसुमती मौलिमहापद्मनिधिप्रभुः। सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः। ईशानमोत्था देवेन्द्रशिखा पवननन्दनः। अग्रप्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवित्। ऐरावतादि सर्वाशा वारणावरणप्रियः। वज्राद्यस्त्रपरिवारो गणचण्डसमाश्रयः। जया जयपरिवारो विजया विजयावहः। अजिताच्युतपादाब्जो नित्या नित्यावतंसितः। विलासिनी कृतोल्लासः सौण्डी सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः। सुभगा संश्रितपदो ललिता ललिताश्रयः। कामिनी कामनः काममालिनी केळिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः। नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जो हुं बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणस्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासो मदघूर्णितलोचनः। उच्छिष्टगण उच्छिष्टगणेशो गणनायकः। सार्वकालिकसंसिद्धिर्नित्यशैवो दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिरथो ह्यच्युतो मृतमक्षरम्। अप्रतत्योक्षयो जय्यो नाधारो नामयो मलः। अमोघसिद्धिरद्वैतमघोरो प्रमिताननः। अनाकारोऽब्धिभूम्यग्निबलज्ञो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवज्जितः। आखुकेतन आशापूरक आखुमहारथः। इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः। इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः। इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः। इत्मप्रिय इडाभाग इडाधामेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानसुत इतिह। ईषणात्रयकल्पान्त ईहा मात्रविवर्जितः। उपेन्द्र उडुभृन्मौलिरुण्डेरकबलिप्रियः। उन्नतानन उत्तुङ्ग उदारत्रिदशाग्रणीः। ऊर्जस्वानूष्मलमद ऊहापोहदुरासदः। ऋग्यजुः सामसम्भूतिर्वृद्धिसिद्धिप्रवर्तकः। रुचिचित्तैकसुलभः ऋणत्रयविमोचकः। लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषां। लुप्तश्रीर्विमुखाचानां लूता विस्फोटनाशनः। एकारपीठमध्यस्थ एकपादकृतासनः। एजिताखिलदैत्यश्रीरेधिताखिलसंश्रयः। ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेष ऐरावतनिभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्यधुर्य औन्नत्यनिस्वनः। अङ्कुशः सुरनागानामङ्कुशः सुरविद्विषाम्। असमस्तविसर्गान्तपदेषु परिकीर्तितः। कमण्डलुधरः कल्पः कपर्दी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बगोलकाकारः कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत्। खर्वः खड्गप्रियः खड्गखातान्तस्थः खनिर्मलः। खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः। गुणाढ्यो गहनो गस्थो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गज्जो गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः। घण्टाघर्करिकामाली घटकुम्भो घटोदरः। चण्डश्चण्डेश्वरसहृच्चण्डीशश्चण्डविक्रमः। चराचरपतिश्चिन्तामणिचर्वणलालसः। छन्दश्छन्दो वपुश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः। जगद्योनिर्जगत्साक्षी जगदीशो जगन्मयः। जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः। झलज्झलोल्लसत्तानझङ्कारिभ्रमराकुलः। टङ्कारस्फारसंरावष्टङ्कारिमणिनूपुरः। धत्वयी पल्लवान्तस्थः सर्वमन्त्रैकसिद्धिदः। डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो ढौको ढुण्ढिविनायकः। तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्थाणुप्रियस्थाता स्थावरं जङ्गमं जगत्। दक्षयज्ञप्रमथनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः। दन्तप्रभिन्नाभ्रमालो दैत्यवारणदारणः। दंष्ट्रालग्नद्विपघटो देवार्थनृगजाकृतिः। धनधान्यपतिधन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदम्। परात्परः पशुपतिः पशुपाशविमोचकः। पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः। पद्मप्रसन्ननयनः प्रणताज्ञानमोचनः। प्रमाणप्रत्ययातीतः प्रणतात्तिनिवारणः। फलहस्तः फणिपतिः फेत्कारः फाणितप्रियः। बाणाचिताङ्घ्रियुगलो बालकेळिकुतूहली। ब्रह्म ब्रह्माचितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः। महाबलो महावीर्यो महाप्राणो महामनाः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्ष्यं लक्ष्यप्रदो लक्ष्यो लयस्थो लड्डुकप्रियः। लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्रिवज्रनिवारणः। विश्वबन्धनविष्कम्भाधारो विश्वेश्वरप्रभुः। सप्तब्रह्मसमप्राप्य शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयः शरण्यः शिखरेश्वरः। षट् ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः। संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजम्। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः। साक्षी समुद्रमथनः स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पः सामगानरतः सुखे। हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक्। हव्यो हुतप्रियो हर्षो हृल्लेखामन्त्रमध्यगः। क्षेत्राधिपक्षमाभर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरक्षेमानन्दक्षोणीसुरद्रुमः। धर्मप्रदोत्थदः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः। सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः। मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारसमनो दुःखभञ्जनकारकः। लवस्त्रुटिः कलाकाष्ठा निमेषस्तत्परक्षणः। घटीमुहूर्तं प्रहरो दिवानक्तमहर्निशम्। पक्षो मासोऽयनं वर्षं युगं कल्पो महालयः। राशिस्तारातिथिर्योगो वारः करणमंशकम्। लग्नं होरा कालचक्रं मेरुः सप्तर्षयो ध्रुवः। राहुर्मन्दः कविज्जीवो बुधो भौमः शशिरविः। कालः सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत्। भोरापोऽग्निर्मरुद्व्योमाहं कृतिः प्रकृतिः पुमान्। ब्रह्मा विष्णुः शिवो रुद्रः ईशः शक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवः खगाः। समुद्राः सरितः शैला भूतं भव्यं भवोद्भवः। साङ्ख्यं पातञ्जलं योगः पुराणानि श्रुतिस्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम्। वैखानसं भागवतं सात्वतं पाञ्चरात्रकम्। शैवं पाशुपतं कालामुखं भैरवशासनम्। शाक्तं वैनायकं सौरं जैनमार्हतसंहिता। सदः सद्व्यक्तमव्यक्तं सचेतनमचेतनम्। बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा श्रौषट् वौषट् वषण्णमः। ज्ञानं विज्ञानमानन्दो बोधः संविच्छमो यमः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीर एकानेकस्वरूपधृक्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः। त्रिधा मातृकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः। चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्य पञ्चकृत्यकृत्। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकरः पञ्चप्रणवभावितः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः। षट्कोणपीठः षट्चक्रधामा षट्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः। षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः। षट्तर्कदूरः षट्कर्मनिरतः षड्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः। सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः। सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः। सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः। अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः। अष्टशक्तिसंवृद्धश्रीरष्टैश्वर्यप्रदायकः। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः। नवनागासनाध्यासी नवनिध्यनुशासिता। नवद्वारपुराधारो नवाधारनिकेतनः। नवनारायणस्तुत्यो नवदुर्गानिषेवितः। नवनाथमहानाथो नवनागविभूषणः। नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशासाव्यापि विग्रहः। एकादशादिभिरुद्रस्तुत एकादशाक्षरः। द्वादशोत्तण्डदोत्तण्डो द्वादशान्तनिकेतनः। त्रयोदशाभिदाभिन्न विश्वे देवाधिदैवतम्। चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः। चतुर्दशादिविद्याढ्यश्चतुर्दशजगत्प्रभुः। साम पञ्चदश पञ्चदशी सीतांशु निर्मलः। षोडशाधारनिलयः षोडशस्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्तदशः सप्तदशाक्षरः। अष्टादशद्वीपपतिरष्टादशपुराणकृत्। अष्टादशौषधिसृष्टिरष्टादशविधिस्मृतः। 18 लिपिव्यष्टिसमष्टिज्ञानकोविदः। 21 पुमानेकविंशत्यङ्गुलिपल्लवः। 24 तत्त्वात्मा 25 पूरुषः। 27 तारेशः 27 योगकृत्। 32 भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः। 36 तत्त्वसम्भूतिरष्टत्रिंशत्कलातनुः। नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः। 50 अक्षरश्रेणी 50 रुद्रविग्रहः। 50 विष्णुशक्तेशः 50 मातृकालयः। 52 वपुश्रेणी 63 अक्षरसंश्रयः। 64 निर्णेता 64 कलानिधिः। 64 महासिद्धयोगिनी वृन्दवन्दितः। 68 महातीर्थक्षेत्रभैरवभावनः। 94 मन्त्रात्मा 96 प्रभुः। शतानन्दः शतधृतिः शतपत्रायते क्षणः। शतानीकः शतमखः शतधारावरायुधः। सहस्रपत्रनिलयः सहस्रफणभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। 10 सहस्रफणभृत्फणिराजकृतासनः। 88 सहस्राद्यमहर्षिस्तोत्रयन्त्रितः। लक्षाधीशप्रियाधारो लक्षाधारमनोमयः। 4 लक्षजपप्रीतश्चतुर्लक्षप्रकाशितः। 84 लक्षाणां जीवानां देहसंस्थितः। कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः। शिवाभवाध्युष्टकोटिविनायकधुरन्धरः। 7 कोटिमहामन्त्रमन्त्रितावयवद्युतिः। 33 कोटिसुरश्रेणी प्रणतपादुकः। अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः। इति वैनायकं नाम्नां सहस्रमिदमीरितम्। इदं ब्राह्मे मुहूर्ते वै यः पठेत् प्रत्यहं नरः। करस्थं तस्य सकलमैहिकामुष्मिकं सुखम्। आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः। मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमतिरूपता। सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता। जगत्संयमनं विश्वसंवादो वादपाटवम्। सभा पाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवच्चसम्। औन्नत्यं च कुलं शीलं प्रतापो वीर्यमार्यता। ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायिता। धनधान्याभिवृद्धिश्च सकृदस्य जपाद् भवेत्। वश्यं चतुर्विधं नृणां जपादस्य प्रजायते। राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः। जप्यते यस्य वश्यार्थं सदा सस्तस्य जायते। धर्मार्थकाममोक्षाणामनायासेन साधनम्। शाकिनी डाकिनी रक्षो यक्षो रगभयापहम्। साम्राज्यसुखदं चैव समस्तरिपुमर्दनम्। समस्तकलहध्वंसी दग्धबीजप्ररोहणम्। दुःखप्रशमनं क्रुद्धस्वामिचित्तप्रसादनम्। षट्कर्माष्टमहासिद्धित्रिकालज्ञानसाधनम्। परकृत्योपशमनं परचक्रविमर्दनम्। सङ्ग्रामरङ्गे सर्वेषामिदमेकं जयावहम्। सर्ववन्ध्यात्वदोषज्ञं गर्भरक्षैककारणम्। पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदम्। देशे तत्र न दुर्भिक्षमीतयो दुरितानि च। न तद्गृहं जहाति श्रीर्यत्रायं पठ्यते स्तवः। क्षयकुष्ठप्रमेहार्मो भगन्धरविशोचिकाः। गुल्मं प्लीहानमस्सानमतिसारं महोदरं। कासं श्वासमुदावर्तं शूलशोकादिसम्भवम्। शिरोरोगं वमिं हिक्कां गण्डमालामरोचकं। वातपित्तकफद्वन्द्वत्रिदोषजनितज्वरम्। आगन्तुं विषमं शीतमुष्णं चैकाहिकादिकम्। इत्याद्युक्तमनुक्तं वा रोगं दोषादिसम्भवम्। सर्वं प्रशमयत्यासु स्तोत्रस्यास्य सकृज्जपात्। सकृत्पाठेन संसिद्धिस्त्रिसूत्रपतितैरपि। सहस्रनाममन्त्रोऽयं जपितव्यः शुभाप्तये। महागणपतिस्तोत्रं सकामः प्रजपन्निदम्। इच्छितान् सकलान् भोगानुपभुज्येह पार्थिवान्। मनोरथफलैर्दिव्यैर्व्योमयानैर्मनोरमैः। चन्द्रेन्द्रभास्करोपेन्द्रब्रह्मसर्वादिसद्मसु। कामरूपः कामगतिः कामतो विचरन्निह। भुक्त्वा यथेप्सितान् भोगानभीष्टान् सह बन्धुभिः। गणेशानुचरो भूत्वा महागणपतिः प्रियः। नन्दीश्वरादिसानन्दी नन्दितः सकलैर्गणैः। शिवाभ्यां कृपया पुत्र निर्विशेषं च लालितः। शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः। जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते। निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेश तत्परः। योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंस्थितः। निरन्तरोदितानन्दे परमानन्दसंविदि। विश्वोत्तीर्णे परे पारे पुनरावृत्तिवर्जिते। लीनो वैनायके धाम्नि रमते नित्यनिर्वृतः। यो नाम बिर्हुनेदेतैरर्चयेत् पूजयेन्नरः। राजानो वश्यतां यान्ति रिपवो यान्ति दासताम्। मन्त्राः सिद्ध्यन्ति सर्वेऽपि सुलभास्तस्य सिद्धयः। मूलमन्त्रादपि स्तोत्रमिदं प्रियतरं मम। नभस्ये मासि शुक्लायां चतुर्थ्यां मम जन्मनि। दूर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत्। अष्टद्रव्यैर्विशेषेण जुहुयाद्भक्तिसंयुतः। तस्येप्सितानि सर्वाणि सिद्ध्यन्त्यत्र न संशयः। इदं प्रजप्तं पठितं पाठितं श्रावितं श्रुतं। व्याकृतं चर्चितं ध्यातं विमृष्टमभिनन्दितम्। इहामुत्र च सर्वेषां विश्वैश्वर्यप्रदायकं। स्वच्छन्दचारिणाप्येष येनायं धार्यते स्तवः। स रक्ष्यते शिवोद्भूतैर्गणैरध्युष्टकोटिभिः। पुस्तके लिखितं यत्र गृहे स्तोत्रं प्रपूजयेत्। तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरम्। गणं जयो गणपतिर्हेरम्बोधरणीधरः। गणं जयो गणपतिर्हेरम्बोधरणीधरः। महागणपतिर्लक्षप्रदक्षिप्रप्रसादनः। अमोघसिद्धिरमितो मन्त्रश्चिन्तामणिर्निधिः। सुमङ्गलो बीजमाशापूरको वरदः शिवः। काश्यपो नन्दनो वाचा सिद्धो डुण्ढिविनायकः। मोदकैरेभिरत्रैकविंशत्या नामभिः पुमान्। यस्तौति मत्कतमना ममाराधन तत्परः। स्तुतो नाम्नां सहस्रेण तेनाहं नात्र संशयः। इति श्रीगणेशपुराणे उपासनाखण्डे महागणपतिप्रोक्तं श्रीमहागणपतिसहस्रनामस्तोत्रं सम्पूर्णम्। ॐ गजाननाय नमः। ॐ गणाध्यक्षाय नमः। ॐ विघ्नराजाय नमः। ॐ विनायकाय नमः। ॐ द्वैमातुराय नमः। ॐ द्विमुखाय नमः। ॐ प्रमुखाय नमः। ॐ सुमुखाय नमः। ॐ कृतिने नमः। ॐ सुप्रदीपाय नमः। ॐ सुखनिदये नमः। ॐ सुराध्यक्षाय नमः। ॐ सुरारिघ्नाय नमः। ॐ महागणपतये नमः। ॐ मन्याय नमः। ॐ महाकालाय नमः। ॐ महाबलाय नमः। ॐ हेरम्बाय नमः। ॐ लम्बजठराय नमः। ॐ हयग्रीवाय नमः। ॐ महोदराय नमः। ॐ मदोत्कटाय नमः। ॐ महावीराय नमः। ॐ मन्त्रिणे नमः। ॐ मङ्गलस्वराय नमः। ॐ प्रमथाय नमः। ॐ प्रथमाय नमः। ॐ प्राज्ञाय नमः। ॐ विघ्नकर्ते नमः। ॐ विघ्नहन्त्रे नमः। ॐ विश्वनेत्रे नमः। ॐ विराट्पतये नमः। ॐ श्रीपतये नमः। ॐ वाक्पतये नमः। ॐ शृङ्गारिणे नमः। ॐ आश्रितवत्सलाय नमः। ॐ शिवप्रियाय नमः। ॐ शीघ्रकारिणे नमः। ॐ शाश्वताय नमः। ॐ बलाय नमः। ॐ बलोत्थिताय नमः। ॐ भवात्मजाय नमः। ॐ पुराणपुरुषाय नमः। ॐ पूष्णे नमः। ॐ पुष्करोत्क्षिप्तवारिणे नमः। ॐ अग्रगण्याय नमः। ॐ अग्रपूज्याय नमः। ॐ अग्रगामिने नमः। ॐ मन्त्रकृते नमः। ॐ चामीकरप्रभाय नमः। ॐ सर्वाय नमः। ॐ सर्वोपास्याय नमः। ॐ सर्वकर्त्रे नमः। ॐ सर्वनेत्रे नमः। ॐ सर्वसिद्धिप्रदाय नमः। ॐ सर्वसिद्धये नमः। ॐ पञ्चहस्ताय नमः। ॐ पार्वतीनन्दनाय नमः। ॐ प्रभवे नमः। ॐ कुमारगुरवे नमः। ॐ अक्षोभ्याय नमः। ॐ कुञ्जरासुरभञ्जनाय नमः। ॐ प्रमोदाय नमः। ॐ मोदकप्रियाय नमः। ॐ कान्तिमते नमः। ॐ धृतिमते नमः। ॐ कामिने नमः। ॐ कपित्थवनप्रियाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ ब्रह्मरूपिणे नमः। ॐ ब्रह्मविद्यादिदानभुवे नमः। ॐ जिष्णवे नमः। ॐ विष्णुप्रियाय नमः। ॐ भक्तजीविताय नमः। ॐ जितमन्मथाय नमः। ॐ ऐश्वर्यकारकाय नमः। ॐ ज्यायसे नमः। ॐ यक्षकिन्नरसेविताय नमः। ॐ गङ्गासुताय नमः। ॐ गणाधीशाय नमः। ॐ गम्भीरनिनदाय नमः। ॐ वटवे नमः। ॐ अभीष्टवरदायिने नमः। ॐ ज्योतिषे नमः। ॐ भक्तनिधये नमः। ॐ भावगम्याय नमः। ॐ मङ्गलप्रदाय नमः। ॐ अव्यक्ताय नमः। ॐ अप्राकृतपराक्रमाय नमः। ॐ सत्यधर्मिणे नमः। ॐ सखये नमः। ॐ सरसाम्बुनिधये नमः। ॐ महेशाय नमः। ॐ दिव्याङ्गाय नमः। ॐ मणिकिङ्किणीमेखलाय नमः। ॐ समस्तदेवतामूर्तये नमः। ॐ सहिष्णवे नमः। ॐ सततोत्थिताय नमः। ॐ विघातकारिणे नमः। ॐ विश्वदृशे नमः। ॐ विश्वरक्षाकृते नमः। ॐ कल्याणगुरवे नमः। ॐ उन्मत्तवेषाय नमः। ॐ अपराजिते नमः। ॐ समस्तजगदाधाराय नमः। ॐ सर्वैश्वर्यप्रदाय नमः। ॐ आक्रान्तचितत्प्रभवे नमः। ॐ श्रीविघ्नेश्वराय नमः। इति श्रीविघ्नेश्वराष्टोत्तरशतनामावलिः सम्पूर्णम्।